श्री शालग्राम शिलास्तोत्रम्। ओम अस्य श्री शालग्राम शिलास्तोत्र महामन्त्रस्य श्री भगवान् ऋषिः अनुष्टुप् छन्दः श्री नारायणो देवता मम सर्वाभीष्ट सिद्ध्यर्थे श्री शालग्राम शिलास्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवान् उवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्र वसुंधरा। द्वारावती भवं चक्रं तथा वैगण्डकी भवम् उभयोः संगमो यत्र तत्र गंगा समुद्रगा। शालग्रामगता देवाः देवो द्वारावती गतः उभयोः संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलातोऽयं पीत्वा पूयेत तत्क्षणात् अकालमृत्युहरणं सर्वव्याधिविनाशनं। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणां ब्रह्म हत्यादिकं दहेत्। स्नानोदकं पिबेत् नित्यं चक्रांकित शिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्म हत्यां व्यपोहति। अग्निष्टोम सहस्राणि वाजपेय शतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्य भक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योऽस्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्नाः अग्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय संभवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नारायणोद्भवो देवः चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मचक्रं सुदृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरो वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवद्देवः मोक्षदं च प्रकीर्तितः। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं। पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः क्षिपिटे च महादुःखं। शूलाग्रे तोरणं ध्रुवं ललाटे शेषभोगस्तु शीर्षोपरि च काञ्चनं चक्रकाञ्चनवर्णं च वामदेवस्य लक्षणं। पृथुचक्रो नृसिंहो वः कपिलो व्यात् त्रिबिन्दुकः अथवा पञ्चबिन्दुस्तत्पूजनं ब्रह्मचारिणः। लम्बोष्ठे च दरिद्रं स्यात् पिङ्गळे हानिरेव च। लग्नचक्रे भवेद्व्याधिः
विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाबिन्दुः हत्याकोटिविनाशनः तस्मात् सम्पूजये ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रम् यः पठेच्च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम् तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात् इति श्रीभविष्योत्तरपुराणे गण्डकीशिलामाहात्म्ये श्रीकृष्णयुधिष्ठिरसंवादे शालग्रामशिलास्तोत्रं सम्पूर्णम्।